ॐ श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणे भवामः। प्रकरणस्य अस्माकं क्रमे 45 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र ऊर्धमाने क्रीडायां च इति धातुम् आदाय अस्माभिः विमर्शः कृतः। तत्र उपधायाञ्च इति सूत्रं यद्यपि विगतपाठे एव पठितमासीत्, परन्तु तस्य विनियोगः येषु उदाहरणेषु कृतः तानि क्रियापदानि अस्माभिः अग्रे पठितानि। धातोः उपधाभूतयोः रेफहकारयोः हल्परयोः परतः इकः दीर्घः स्यात् इति तस्य अर्थः दृष्टः। व्याख्यायाञ्च अस्य एतत् सूत्रसम्बद्धानि प्रत्युदाहरणानि अथवा दलप्रयोजनानि अपि चर्चितानि। ततः ऊर्धे ऊर्धाञ्चक्रे इत्यादीनि रूपाणि तत्र साधितानि। प्रतिलकारञ्च रूपवाचनम् अस्माभिः कृतम्। ततः कुर्द खुर्द गुर्द गुर्द क्रीडायाम् इत्येते अपि धातवः तत्र पठिताः। एतेषां धातूनां कूर्दते, चुकूर्दे, खूर्दते, गूर्दते, गोदते, जुगुदे इत्यादीनि रूपाणि तत्र साधितानि। ततः शूदक्षरणे इति क्षरणार्थः कश्चन तत्र धातुः अस्माभिः पठितः। तत्र षकारस्य स्थाने सकारो भवति धात्वादेः षस्सः। अतः सूदते, सुषूदे इत्यादीनि तत्र रूपाणि भवन्ति इति अस्माभिः उक्तम्। ततः तत्र धातुपाठे तत्रापि इदानीन्तनधातुपाठः यः वर्तते तत्र शोपदेशानां धातूनां सोपदेशानां च धातूनाम् इदमित्थन्तया अयमेव षकारादिः अयन्तु सकारादिः इति वक्तुं तत्र न शक्नुमः। कुतः धातुपाठस्य परिभ्रष्टत्वात् इत्युक्तं तत्र व्याख्यायाम्। अतः शिष्यपरम्परया समग्रेऽपि धातुपाठे एते धातवः शोपदेशाः वर्तन्ते, एते च धातवः सोपदेशाः वर्तन्ते इति विवेकः क्रियते। अतः तादृशः सोऽयं विवेकः यः शिष्यपरम्परया लब्धः, आचार्यशिष्यपरम्परया यः लब्धः, सः कारिकया एकया तत्र उपनिबद्धः सः विषयः। तत्र कारिका इत्थम् अस्माभिः पठिता। सेकसृपुसृस्तृसृजस्तृस्त्यान्ये दन्त्याजन्तरादयः एकाचः शोपदेशाः स्युः श्वष्कस्विदस्वदस्वञ्जस्वपस्मिङः इत्येते। इति एवं रीत्या तत्र उक्तं यत् नाम दन्त्याजन्तषादयः नाम दन्त्यपरकः अचपरकश्च यः षकारः भवति तत्रापि दन्त्यश्च अच्च दन्त्याचौ
तौ अन्तौ अव्यभितपरौ यस्य सः दन्त्याजन्तः तथाविधः यः षकारः आदिः येषान्ते दन्त्याजन्तरादयः इत्येवं विग्रहः अपि अस्माभिः विस्तरेण दृष्टः। नाम यः षकारः नाम दन्त्यपरकः अचपरकश्च यः षकारः तदादयः एकाचः धातवः इदानीं कृतसत्त्वाः सकारादित्वेन परिदृश्यमानाः अपि षकारादित्वेन पाणिना उपदिष्टाः प्रत्येतव्याः इति वार्तिकस्य अथवा श्लोकस्य वार्तिकस्य इति न श्लोकस्य इत्येव श्लोकस्य अस्य अस्माभिः अर्थः दृष्टः। तत्र अन्वयसौकर्यदृष्ट्या दन्त्याजन्तरादयः एकाचः शोपदेशाः स्युः इति तत्र अस्माभिः अन्वयमुखेन यथा व्याख्यात्र अस्माकं कृते बोधितं तथा अवगतम्। तत्र दन्त्याजन्तरादयः एकाचः शोपदेशाः स्युः इत्यत्र कश्चन निषेधोऽपि वर्तते। नाम एतान् धातून् विहायैव ते च स्रेकसृपु सृ स्तृ सृज स्त्रूस्त्यान्य इत्यत्र उक्ताः वर्तन्ते। सोऽयं विषयः अद्यतनपाठे अस्माभिः नाम अग्रे यः पाठः आरप्स्यते तत्र पठनीयः वर्तते। गते पाठे तु एषा कारिका अथवा अयं श्लोकः अस्य श्लोकस्य कश्चिदेव भागः तत्र अस्माभिः व्याख्यातः अथवा व्याख्यायां पठितः। अधुना अग्रिमपाठस्य आरम्भात् पूर्वं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः काः आसन् इति इङ्गितत्वेन ईषत् पठ्यते। तत्र उक्तम् एकाचः किं सोऽसूत्र्यते सूत्रवेष्टने चुरादिरदन्तः अनेकाच् यद्यप्येकाचिति भाष्येन दृश्यते तथापि इयं विधौ सोऽसूच्यते भाष्यं तत्र मानमिति बोध्यम् एवञ्च साधसंसिद्धौ इत्यादौ सकारपाठस्यैव दृश्यमानत्वेऽपि षोपदेशत्वमेव इति व्याख्यायाः अयं भागः स्पृष्टः। नाम एतावन्तः भागः गतपाठे स्पृष्टः। अधुना तावत् अग्रे अस्माभिः पठनीयं वर्तते। एषः गतपाठः 54 पाठः भुवादिप्रकरणस्य प्रवृत्तः। इदानीं 55 पाठः भुवादिप्रकरणस्य अस्य अस्माकं क्रमे तत्र भवति आरब्धः। तत्र उच्यते ननु सेकृगतौ सृप्लुगतौ सृगतौ सृजविसर्गे एते मूले पठिताः वर्तन्ते खलु सेक् सृप् सृ सृज स्तृ सृज सेकृ सुप्लृ सुप्लु सृ सृज कथयति एते चत्वारः अचपरकसादयः एवं खलु। प्रकृते सकारात् परतः अच् वर्णः वर्तते। सेक् इत्यत्र सकारात् परतः ए इति दृश्यते। सृप् इत्यत्र सकारात् परतः ऋवर्णः दृश्यते। सृज् इत्यत्र सकारात् परतः ऋवर्णः दृश्यते। एवं किल। कथयति स्त्रिय आच्छादने ऋदन्तः श्नुविकरणः एवं खलु इति कश्चन धातुः वर्तते। अपरः स्त्रुञ आच्छादने ऋदन्तः श्नाविकरणः नाम क्रियादिगणः गणीयः। श्नुविकरणः नाम स्वादिगणीयः। अग्रे यदि स्त्यै शब्दसङ्घातयोः
तत्र मूले एव एते धातवः परिगणिताः सन्ति। क्रमभेदेन अग्रे पृष्ठे परिगणिताः सन्ति, परन्तु परिगणिताः सन्ति। कथ्यते एते त्रयः दन्त्यपरकसादयः। एतेभ्यः परतः दन्त्यवर्णः वर्तते, आरम्भे च सकारः वर्तते। पूर्वं किमुक्तं? यदि सकारात् परतः षकारात् परतः वा भवन्तः अचं वा दन्त्यवर्णं वा पश्यन्ति, सः शोपदेशः एव धातुः धातुपाठे पठितः इत्येव तत्र चिन्तनीयम्। तर्हि एतेपि एतेषु कतिचन अचपरकाः वर्तन्ते, कतिचन दन्त्यपरकाः वर्तन्ते, एवं खलु? एवं किल? स्त्रू स्त्यै इत्यादिषु सकारात् परतः दन्त्यः वर्तते। नाम शोपदेशाय यः नियमः कृतः दन्त्याजन्तषादयः इति, सः नियमः अत्र सङ्गच्छते सङ्घटते वा, एवं किल? तत्र अग्रे कथयति एतेषां सप्तानामपि शोपदेशत्वं स्यात्। तर्हि एतेषामपि शोपदेशत्वं स्यादेव खलु, यतोहि दन्त्याजन्तषादयः इत्युक्तं खलु। कथयति इति अतिव्याप्तिमाशङ्क्य, एतादृशम् अतिव्याप्तिं पुरस्कृत्य, अथवा अतिव्याप्तेः आशङ्कां पुरस्कृत्य तद्भिन्नत्वं विशेषणम् आह। नाम तद्भिन्नत्वं विशेषणम् आह। किं? सेकसृपसृस्तृसृजसृस्त्यान्ये इति। एवं खलु? कथं विग्रहः? सेक् च, सृप् च, स्तृ च, सृप् च, सृ च, स्तृ च, सृज च, स्तृ च, स्त्यश्च। सेक सृप सृ स्तृ सृज स्तृ स्त्याः, एवं किल? ततः नाम इतरेतरयोगद्वन्द्वः खलु वयं। ततः सेक सृप सृ स्तृ सृज स्तृस्त्येभ्यः अन्ये सेक सृप सृ स्तृ सृज स्तृस्त्यान्ये। एवं पञ्चमी समासः, पञ्चमी तत्पुरुषसमासः। एवञ्च इतरेतरयोगद्वन्द्वगर्भपञ्चमी तत्पुरुषसमासः अस्मिन् पदे वर्तते। नाम एतेभ्यः अन्ये ये सन्ति, एते न एते के? एते कति? स्रेक सृप सृ स्तृ सृज स्तृ स्त्यै स्त्यै स्त्या नाम स्त्यै, सप्त वर्तन्ते। एतान् सप्त विहाय ये तत्र दन्त्याजन्तषादयः वर्तन्ते, एकाचः शोपदेशाः ते भवन्ति, ते शोपदेशाः भवन्ति। एते तु न, एतेभ्यः परतः दन्त्यवर्णः भवतु अथवा अज्वर्णः भवतु नाम इति भावः। एवं किल? तर्हि तत्र अग्रे कथयति स्त्यै धातोः कृतात्वस्य, नाम इदानीं स्त्यै इति ऐ इति अस्ति खलु, तत्र आत्वं यदि क्रियते, कथयति कृतात्वस्य निर्देशः, नाम तत्र आत्वं विधाय निर्देशः कृतः वर्तते। नाम कृत आत्वं वा कृत अत्वं वा, अत्वं प्रायः इति चिन्तयामि। अथवा आत्वं चेत् तर्हि तु स्त्या इति भवेत्। तर्हि तु विश्वपाभ्यः इति वत् विग्रहः कर्तव्यः। मया स्त्येभ्यः इत्युक्तं खलु, तर्हि स्त्याभ्यः इति वा विग्रहः कर्तव्यः। नाम आकारान्ततया तर्हि सूत्रं पदमिदं व्यवहर्तव्यं स्यात्। तद्भविष्यत्येव। तद्भवन्तः नाम वयं कर्तुं शक्नुमः एव, तत्र क्लेशो नास्ति। यदि कृतात्वस्य इत्यस्य कृत आत्वस्य इत्येवं विग्रहं कुर्मः, यदि कृत अत्वस्य इति विग्रहं कुर्मः तर्हि तु क्लेशः नास्ति भवतु नाम। कथयति निर्देशः, नाम एवं रीत्या तस्य निर्देशः श्लोके समावेशार्थः, नाम श्लोके समावेशः भवतु। पद्यस्य
मर्यादा रक्षिता भवतु अनुष्टुभिः। अत्र 8 स्वराक्षराणि यानि सन्ति तानि व्यवस्थितक्रमेण यत्र यथा लघुः यथा दीर्घः एवं नाम यथा गुरुसंज्ञकः अपेक्षितः सः तथा लब्धः भवतु। अतः प्रकृते एवं रीत्या कृतात्वत्वेन निर्देशः कृतः वर्तते इति भावः। पश्यन्तु, सेक् एकाक्षरं, सृप् 2, सृ 3, stृ 4, सृ 5, ज 6, stृ 7, स्त्या 8। सम्यक्। एकः पादः अन्ये अग्रे गच्छन्तु। ञे दन्त्याजन्तषादयः इति द्वितीयः पादः। सम्यक्। नाम श्लोकनिर्माणसमये इदं तत्र अन्तर्भवतु छन्दोभङ्गत्वम् अथवा छन्दोभङ्गापत्तिः न स्यात्। तदर्थं प्रकृतिकृतात्वस्य निर्देशः आश्रितः वर्तते इति भावः। स्त्यै धातुः कथयति? स्त्यै इति ऐकारान्तस्य निर्देशे स्त्यायन्य इति एकाक्षरस्य आधिक्यापत्तेः। नाम स्त्यै इति ऐकारान्तत्वेनैव निर्देशः क्रियेत यदि तर्हि स्त्यै अन्ये पुनः तत्र एचोयवायावः इत्यनेन आयादेशः भवेत् तर्हि स्त्यायन्ये स्त्याय य इत्यत्र एकः स्वराक्षरः इतोपि वृद्धः स्यात्। तस्मात् प्रकृते श्लोकस्य पूर्वार्धे 17 मात्राः स्युः। यद्यपि 16 एव भवन्ति, नाम 8 एकस्मिन् पादे 8 अपरस्मिन् च पादे इति भावः। एवं किल? अतः एवं कृतात्वस्य निर्देशः अत्र श्लोकनिर्माणसौकर्यदिशा कृतः वर्तते। धातुस्तु अत्र स्त्यै इत्येव वर्तते इति भावः। समीचीनम्। इति अस्माभिः कारिकायाः तत्र 3 भागाः व्याख्याताः इति अथवा पठिताः इति कथयितुं शक्यते। येन श्वश्कस्विदुसुद् इत्यादि अपि दृश्यते मूले, तस्य नाम अन्ते तत् कुतः पठितं तदपि द्रष्टव्यम् अस्ति। तदर्थं व्याख्याता कञ्चन पूर्वपक्षम् उपस्थापयन् अग्रे कथयन् अस्ति। किं कथयति पश्यन्तु। नन्वेवमपि श्वश्कगतौ इति कश्चन धातुः मूले पठितः खलु, श्लोकेऽपि पश्यन्तः भवन्तु। गत्यर्थकः सः धातुः। ञेष्विता गात्रप्रस्रवणे श्वद आस्वादने श्वञ्ज परिष्वङ्गे कति जाताः? श्वश्क ञेष्विदा श्वद श्वञ्ज। अग्रे ञेष्वपशये 5 एवं खलु। श्मिङ् ईषद्धसने 6 इति श्वश्क स्विद स्वद स्वञ्ज स्वप स्मिङ् एवं 6 वर्तन्ते। तर्हि इत्येतेषु सकारस्य दन्त्यपरकत्वाभावात् अचपरकत्वाभावात् च। सम्यक्। नाम प्रकृते पश्यन्तु, आरम्भे सकारः यः वर्तते, नाम यस्य स्थाने षकारत्वेन पाठः कृतः वर्तते, तस्मात् परतः न तु दन्त्यवर्णः वर्तते, सर्वत्र आधिक्येन वकारः वर्तते। श्मिङ् इत्यत्र मकारः च वर्तते। एवं खलु? सः न तु दन्त्यवर्णः वर्तते, यतोहि वकारस्य दन्तोष्ठमित्युच्यते। न च तत्र दन्त्यपरकत्वमपि नास्ति, अचपरकत्वमपि नास्ति। न च तत्र तस्मात् सकारात् अथवा यः षकाररूपेण दृश्यमानः अस्ति सकारः अत्र, तस्मात् परतः अच् अपि नास्ति। तदेव कथयति अचपरकत्वाभावात् च षोपदेशेषु असङ्ग्रहः। षकारोपदेशेषु प्रकृते
असङ्ग्रहः स्यात्। नाम शोपदेशेषु एतेन पठ्येरन् यः नियमः एतावता अस्माभिः पठितः कः दन्त्यादन्तषादयः इति कथयति। असङ्ग्रहः स्यात् इति अव्याप्तिमाशङ्क्य तानपि सङ्गृह्णाति इति किल। एवं रीत्या अतिव्याप्तिं नैव अत्र अव्याप्तिदोषः वर्तते। सेक्सृ इत्यत्र अतिव्याप्तिदोषः आसीत्, अत्र अव्याप्तिदोषः वर्तते। कथयति अव्याप्तिमाशङ्क्य तानपि सङ्गृह्णाति, नाम तेषामपि सङ्ग्रहम् अत्र करोति इति भावः। एवं किल। नाम तेषां पृथक्तया शोपदेशेषु पाठं करोति इति भावः। श्वश्क स्विद स्वद् स्वञ्ज स्वस्मिन् इति एवं खलु इत्यस्ति। अपि इति शेषः, नाम एते अपि शोपदेशाः सन्ति इति भावः। एवं किल। इति एतया कारिकया सुष्ठु अस्माभिः ज्ञातुं शक्यते। धातुपाठे, समग्रेपि धातुपाठे सेकसृप् इत्यादीन् धातून् विहाय दन्त्याजन्तषादयः ये वर्तन्ते, एकाचः तेषोपदेशाः वर्तन्ते। किञ्च दन्त्याजन्तषादयः न वर्तन्ते ये ते श्वश्कादयः षट् अपि शोपदेशाः एव वर्तन्ते इति भावः। समीचीनम् इति कश्चन विशेषः अत्र भवति। ततः तत्र उच्यते अपीति शेषः इति। कस्मिन् एतदुक्तमेव, नाम एते अपि, नाम शुष्कादयः अपि शोपदेशाः एव। इदानीम् अग्रिमविचारं प्रति गच्छामः। नाम एतत् सम्बद्धः एव, परन्तु अग्रे उच्यते किञ्चित्। किमुच्यते पश्यामः। ननु स्वर शब्दोपतापयोः इति कश्चन धातुः। कः धातुः? स्वर शब्दोपतापयोः। कथयति इत्यादीनामपि दन्त्यवकारपरकत्वात्। एवं किल। नाम दन्त्यवकारपरकत्वं वर्तते खलु। वकारः तत्र दन्त्यः वर्तते एव खलु। कथयति शोपदेशत्वं स्यात्, यतोहि दन्त्याजन्तषादयः इत्युक्तं खलु। तर्हि वकारः तत्र केवलः दन्त्यः इति नास्ति, परन्तु वकारस्य दन्तोष्ठं, तत्र ओष्ठम् इति ओष्ठौ इति उच्चारणस्थानम् एकम् अतिरिक्ततया तत्र वर्तते। दन्त्यस्तु अस्ति एव खलु सः, वा न वा? दन्त्याजन्तषादयः इत्येव खलु उच्यते। अतः एतेषामपि शोपदेशत्वं स्यात् इत्यतः अतः उच्यते। किमुच्यते? दन्त्यः केवलदन्त्यः इति मूले पश्यन्तु। दन्त्यः केवलदन्त्यः, न तु दन्तोष्ठजोऽपि इति। दन्त्यो नाम केवलदन्त्यः एव धातुः अत्र ग्राह्यः। दन्तोष्ठजः तु न ग्राह्यः, यस्य ओष्ठौ इत्यपि उच्चारणस्थानं भवति, तन्न यथा वकारः अस्ति तादृशः न ग्राह्यः। कथयति कुदित्यताः श्वश्कादीनाम् इति मूले पश्यन्तु। श्वश्कादीनां पृथग्ग्रहणात् ज्ञापकात् इति। नाम श्वश्कादीनां पृथग्ग्रहणं कृतं, नाम यदि तत्र दन्त्योष्ठजः अपि गृह्यते स्म, तर्हि तु दन्त्याजन्तषादयः इत्यनेन वचनेन एव तस्यापि ग्रहणम् अत्र कर्तुं शक्यते स्म। तर्हि श्वश्क स्विद् स्वद् स्वञ्ज स्वप् इत्यादीनां पृथक्तया ग्रहणं कुतः कर्तव्यं, किमर्थं च कर्तव्यं भवति स्म। अतः पृथक्तया एतेषां ग्रहणं कृतं, तद्ग्रहणेन ज्ञायते प्रकृते दन्तोष्ठजः एव, नाम दन्त्यः शुद्धः दन्त्यः एव तत्र ग्राह्यः, न तु दन्त्योष्ठजः अपि षकारात् परतः भवतु इति भावः। एवं खलु। कथयति अन्यथा दन्त्यपरकत्वादेव सिद्धे, नाम दन्त्यपरकत्वादेव सिद्धे श्वश्कादिग्रहणं व्यर्थं स्यात् इति भावः। सम्यक्। कथयति यद्यपि श्वश्क
शुष्कतिः अत्र भाष्ये न दृश्यते एवं किल शुष्कधातुः भाष्ये न दृश्यते कथं तथापि सुब्धातुष्ठिवु शुष्कतीनां सत्त्वप्रतिषेधः इति वार्तिकातल्लाभिति भावः नाम वार्तिके तत्र शुष्कित्यस्य ग्रहणं कृत्वा षत्वप्रतिषेधः उक्तः वर्तते सम्यक् तर्हि तत्र षत्वस्य प्राप्तिरेव न स्यात् यदि शोपदेशत्वं तस्य न स्यात् एवं खलु अन्यथा तत्र आदेशप्रत्ययोः अथवा अन्यं किमपि षत्वविधानं प्राप्तमेव न भवति स्म अतः एतद्वार्तिकविधानेन अथवा अत्र वार्तिके श्वष्क इति धातोः अपि सत्त्वप्रतिषेधः नाम सकारत्वप्रतिषेधः यः उक्तः तेन ज्ञायते यत् प्रकृते शोपदेशेषु शुष्क इति धातुरपि ग्राह्यः अतः भाष्येन उक्तं चेदपि वार्तिके तत्र सङ्कलनसामर्थ्यात् अथवा सत्त्वप्रतिषेधसामर्थ्यात् प्रकृते नाम शुष्क इति धातुरपि गृह्यते इति भावः एवं खलु ततः तत्र एतावान् विस्तरेण विवेकः अस्माभिः शोपदेशान् धातून् आदाय अत्र कृतः अधुना प्रकृते वयम् अग्रिमं धातुम् अनुसरामः इतः पूर्वम् अस्माभिः तदेव शूदक्षरणे इति धातुः पठितः आसीत् ततः एव एषा शोपदेशत्वचर्चा अस्माभिः आरब्धा तत्र ह्रादेति इत्युच्यते ह्रादेति धातुः वर्तते मूले अव्यक्ते शब्दे इत्युच्यते यः शब्दः अव्यक्तः भवति स्फुटो न भवति तादृश अर्थे अयं धातुः ह्राद इति उपयुज्यते इति भावः कथयति रेफवान् अयम् इति नाम अयं धातुः रेफवान् वर्तते नाम ह्राद इत्यत्र हकारात् परतः रेफोऽत्र वर्तते इति भावः कथयति अव्यक्तशब्दः अमनुष्यवाक् नाम मनुष्यस्य या वाक् न भवति शुनकस्य अथवा पततः वृक्षस्य बिडालस्य वा अन्येषां ते अव्यक्ताः एव शब्दाः भवन्ति कदाचित् मनुष्यस्यापि असामर्थ्यवशात् अव्यक्तत्वं वाचि आयाति एवं किल स्पष्टतया सः वक्तुं न पारयति तस्मात् अव्यक्तत्वात् तस्य अवगमनमेव न भवति न किं वदति इति नाम वाक्यगतसंस्कारबोधः एव न भवति वाक्यगतसंस्कारः यः तद्गतबोधः एव न भवति इति भावः सम्यक् तर्हि तत्र अग्रे उच्यते व्याख्याता तु लिटं प्रति इङ्गितं करोति परन्तु ततः पूर्वं लटोपि एकं क्रियापदं मूले प्रदत्तं वर्तते ह्रादते इति तत्र ह्रादते ह्रादेते ह्रादन्ते ह्रादसे ह्रादेथे ह्रादध्वे ह्रादे ह्रादावहे ह्रादामहे इत्येवं रीत्या रूपाणि भवन्ति सम्यक् अग्रे उच्यते जह्रादे इति तदेव कथयति अभ्यासस्य ह्रस्वः नाम ह्राद ह्राद ए ह्राद् तत्र ह्रादिशेषः हा ह्राद ए एवं खलु अभ्यासस्य ह्रस्वः इत्यनेन सूत्रेण हा ह्राद ए चुत्वं झकारः गच्छति खलु झ ह्राद ए तदनन्तरं जष्ट्वमपि वक्तव्यं ज ह्राद ए जह्रादे एवं रीत्या रूपाणि भवन्ति तर्हि तत्र जह्रादे जह्रादाते जह्रादिरे एवं किल जह्रादिशे जह्रादाथे जह्रादित्वे जह्रादे जह्रादिवहे जह्रादिमहे इत्येवं रीत्या
तत्र रूपाणि भवन्ति। ततः तत्र लुटि ह्रादिता ह्रादितारो ह्रादितारः ह्रादितासे ह्रादिता साधे ह्रादिता ध्वे ह्रादिता हे ह्रादिता स्वहे ह्रादिता स्महे लुटि ह्रादिष्यते ह्रादिष्येते ह्रादिष्यन्ते ह्रादिष्यसे ह्रादिष्येते ह्रादिष्यध्वे ह्रादिष्ये ह्रादिष्यावहे ह्रादिष्यामहे लोटि ह्रादतां ह्रादेतां ह्रादन्तां ह्रादस्व ह्रादेतां ह्रादध्वं ह्रादै ह्रादावहै ह्रादामहै लङि अह्रादत अह्रादेताम् अह्रादन्त अह्रादथाः अह्रादेताम् अह्रादध्वम् अह्रादे अह्रादावहि अह्रादामहि विधिलिङि ह्रादेत ह्रादेयातां ह्रादेरन् ह्रादेथाः ह्रादेयातां ह्रादेध्वं ह्रादे ह्रादे ह्रादावहे क्षन्तव्यः विधिलिङ्गि खलु ह्रादेय ह्रादेवहि ह्रादेमहि आशीर्लिङ्गि ह्रादिशीष्ट ह्रादिशीयास्तां ह्रादिशीरन् ह्रादिशीष्ठाः ह्रादिशीयास्तां ह्रादिशीध्वं ह्रादिशीय ह्रादिशीवहि ह्रादिशीमहि लुङि अह्रादिष्ट अह्रादिशाताम् अह्रादिशत अह्रादिष्ठाः अह्रादिशाताम् अह्रादिध्वम् अह्रादिशि अह्रादिष्वहि अह्रादिष्महि ततश्च अग्रे तत्र नाम लृङ्लकारे अह्रादिष्यत अह्रादिष्येताम् अह्रादिष्यन्त अह्रादिष्यथाः अह्रादिष्येताम् अह्रादिष्यध्वम् अह्रादिष्ये अह्रादिष्यावहे वहि अह्रादिष्यामहि इत्येवं रूपाणि सम्यक् व्याख्याता अग्रे कथयति ह्लादीति मूले अस्ति ह्लादि सुखे च कथयति चाद् अव्यक्ते शब्दे नाम अव्यक्ते शब्दे अपि अयं धातुः प्रयुज्यते इति भावः। तत्र व्याख्याता कथयति लकारवान् अयं नाम अत्र हकारात् परतः लकारः वर्तते पूर्वस्मिन् धातुः तु हकारात् परतः रेफः आसीत् इत्यर्थः। कथयति श्वीदितोनिष्ठायाम् इति इण्निषेधार्थम् ईत्वम् इति नाम श्वीदितोनिष्ठायाम् इति इटः निषेधः अग्रे वक्ष्यते तप् प्रत्यये परतः क्तब्दु प्रत्यये च परतः अतः तत्र इण् निषेधः अग्रे पठिष्यते तदर्थम् अत्र ह्लादि इत्यत्र इदित्करणं कृतं वर्तते तच्च अनुपदमेव अग्रे पठिष्यते अथवा वक्ष्यते भवतु कथयति नाम मूले तत्र एकं रूपं प्रदत्तं वर्तते किं ह्लादते इति अस्ति खलु अन्यानि रूपाणि वयं वदामः ह्लादते ह्लादेते ह्लादन्ते ह्लादसे ह्लादेते ह्लादध्वे ह्लादे ह्लादावहे ह्लादामहे लिटि जह्लादे जह्लादाते जह्लादिरे जह्लादिषे जह्लादाथे जह्लादिध्वे जह्लादे जह्लादिवहे जह्लादिमहे एवं किल लुट् ह्लादिता ह्लादितारौ ह्लादितारः ह्लादितासे ह्लादितासाथे ह्लादिध्वे ह्लादिताहे ह्लादितास्वहे ह्लादितास्महे लृट् ह्लादिष्यते ह्लादिष्येते ह्लादिष्यन्ते ह्लादिष्यसे ह्लादिष्येते ह्लादिष्यध्वे ह्लादिष्ये ह्लादिष्यावहे ह्लादिष्यामहे लोट् ह्लादतां ह्लादेतां ह्लादन्तां ह्लादस्व ह्लादेतां ह्लादध्वं ह्लादै ह्लादावहि ह्लादामहै इत्येवं रूपाणि लङि अह्लादत अह्लादेताम् अह्लादन्त अह्लादथाः अह्लादेताम् अह्लादध्वम् अह्लादे अह्लादावहि अह्लादामहि विधिलिङि
ह्लादेत ह्लादेयातां ह्लादेरन् ह्लादेथाः ह्लादेयाथां ह्लादेत्थं ह्लादै ह्लादावहि एवं ह्लादेय ह्लादेवहि ह्लादेमहि आशीर्लिङ्गि ह्लादिशीष्ट ह्लादिशीयास्तां ह्लादिशीरन् ह्लादिशीष्ठाः ह्लादिशीयास्तां ह्लादिशीध्वं ह्लादिशीय ह्लादिशीवहि ह्लादिशीमहि सम्यक्। ततः लुङि अह्लादिष्ट अह्लादिशाताम् अह्लादिशत अह्लादिष्ठाः अह्लादिशाताम् अह्लादिष्ठम् अह्लादिशि अह्लादिष्वहि अह्लादिष्महि सम्यक्। अग्रे तत्र अग्रिमः धातुः अवलोक्यते स्वादेधि मूले पश्यन्तु। स्वाद आस्वादने आस्वादनार्थे स्वादधातुः वर्तते। कथयति केवलदन्त्यपरत्वाभावान्नायण्ठोपदेशः परतः केवलदन्त्यः वर्णः नास्ति, परन्तु दन्त्योष्ठजः वर्तते। कः? वकारः। अतः अयं शोपदेशो नास्ति। असिस्वदत् नाम अत एव असिस्वदत् इत्यत्र षत्वं न भवति इति भावः सम्यक् इत्यस्ति। पूर्वं तु असिष्वदत् इत्यत्र विचारः कृतः, तत्र भिन्नः धातुः, तत्र श्वदधातुः किल। निन्दालुङि असिष्वदत् इत्यत्र षकारश्रवणार्थकत्वात् धातुपाठे सकारस्यैव उपदेशे तु असिष्वदत् इत्यत्र सकारस्य आदेशसकारत्वाभावेन षत्वासम्भवात् इति पूर्वमुक्तं किल। परन्तु सः भिन्नः धातुः, अयं तु भिन्नः धातुः। स्वाद इति धातुः अयं वर्तते। तस्य च स्वादयते इत्यस्य लुङि असिस्वदत् इति रूपं भवति। यदि अयमपि शोपदेशत्वेन परिगण्येत तर्हि असिस्वदत् इत्यत्रापि असि इत्यत्र प्रथमं सि इत्यस्य यः इकारः तम् इकाररूपम् ईणमाश्रित्य ततः परतः सकारः यः वर्तते तस्य सकारस्य षत्वं स्यात्। असिष्वदत् इति रूपं स्यात्, तत्तु नापेक्षितं नेष्टं। सम्यक् सम्यक्। अतः तत्र अयं धातुः सकारादिः एव न तु षकारादिः। अतः धात्वादेशः स इत्यस्य प्रसङ्गः अत्र नैव शङ्क्यः। एवं किल। मूले स्वादते इति एकं रूपं दत्तं वर्तते, अन्यानि च रूपाणि अस्माभिः साधनीयानि। स्वादते स्वादेते स्वादन्ते स्वादसे स्वादेथे स्वादध्वे स्वादे स्वादावहे स्वादामहे लिटि सस्वादे सस्वादाते सस्वादिरे सस्वादिशे सस्वादाथे सस्वादित्वे सस्वादे सस्वादिवहे सस्वादिमहे एवं किल। लुटि स्वादिता स्वादितारु स्वादितारः स्वादितासे स्वादितासाथे स्वादिताध्वे स्वादिताहे स्वादितास्वहे स्वादितास्महे। ततश्च तत्र लुटः अग्रिमः प्रयोगः तत्र क्षन्तव्यः लकारः लृट् स्वादिश्यते स्वादिश्येते स्वादिश्यन्ते स्वादिश्यसे स्वादिश्येते स्वादिश्यध्वे स्वादिश्ये स्वादिश्यावहे स्वादिश्यामहे। ततः तत्र लोट् नैव स्वादतां स्वादेतां स्वादन्तां स्वादस्व स्वादेथां स्वादध्वं स्वादै स्वादावहै स्वादामहै लङ् अस्वादता अस्वादेताम् अस्वादन्ता अस्वादथाः अस्वादेथाम् अस्वादध्वम् अस्वादै अस्वादावहै अस्वादामहै। सम्यक्। ततः तत्र विधिलिङ्गलकारः स्वादेत स्वादेयातां स्वादेरन् स्वादेथाः स्वादेयातां स्वादेध्वं स्वादेय स्वादेवहि स्वादेमहि आशीर्लिङ् नैव स्वादिशीष्ट स्वादिशीयास्तां स्वादिशीरन् स्वादिशीष्ठाः स्वादिशीयास्तां स्वादिशीध्वं स्वादिशीय स्वादिशीवहि स्वादिशीमहि एवं किल। तदनन्तरं तत्र कः लकारः अग्रिमः? लुङ्लकारः अस्वादिष्ट अस्वादिषाताम् अस्वादिषत अस्वादिष्ठाः अस्वादिषाताम् अस्वादिष्ठम्
अस्वादिषि अस्वादिष्वहि अस्वादिष्महि लृङ् अस्वादिष्यत अस्वादिष्येताम् अस्वादिष्यन्त अस्वादिष्यथाः अस्वादिष्येताम् अस्वादिष्यध्वम् अस्वादिष्ये अस्वादिष्यावहि अस्वादिष्यावहि अस्वादिष्यामहि। सम्यक्। अग्रे कथयति पर्देति मूले पश्यन्तु। कुत्सिते शब्दे कथयति गुदरवे इत्यर्थः। मूले कथयति व्याख्याता कथयति गुदरवे इत्यर्थः। तत्र सम्पादकः कथयति पादटिप्पण्याम् अन्यत्र पुस्तके मूले एव अयं पाठो दृश्यते। नाम अन्यत्र मूले पुस्तके एव अयं पाठः दृश्यते इति भावः। कः गुदरवे इत्यर्थः। कुत्सितः शब्दः कः नाम गुदरवः इत्यर्थः। गुदः नाम तदेव नाम मलद्वारम् इति। अस्तु। तत्र अपानवायुत्यागवेलायां यः शब्दः भवति तदर्थम् इदमुच्यमानं वर्तते इति भावः। अस्तु। तर्हि कथं रूपाणि? मूले तावत् एकं रूपं पर्दते इत्येकं दत्तमस्ति। पर्दते पर्देते पर्दन्ते पर्दसे पर्देथे पर्दध्वे पर्दे पर्दावहे पर्दामहे खलु। लिट् तत्र पर्द इति वर्तते किल। तर्हि प इत्य नाम हलादिशेषः एव भविष्यति किल। आम् प्रकृते षट्पूर्वाः खयः इति स्थितिर्नास्ति किल। अतः पपर्दे इत्येव तत्र वक्तव्यं। पपर्दे पपर्दाते पपर्दिरे पपर्दिषे पपर्दाथे पपर्दिध्वे पपर्दे पपर्दिवहे पपर्दिमहे एवं खलु। लुट् पर्दिता पर्दितारो पर्दितारः पर्दितासे पर्दितासाधे पर्दिताध्वे पर्दिताहे पर्दितास्वहे पर्दितास्महे एवं किल। तदनन्तरं तत्र लृट् लकारः पर्दिश्यते पर्दिश्येते पर्दिश्यन्ते पर्दिश्यसे पर्दिश्येथे पर्दिश्यध्वे पर्दिश्ये पर्दिश्यावहे पर्दिश्यामहे। लोट् पर्दतां पर्देतां पर्दन्तां पर्दस्व पर्देतां पर्दध्वं पर्दै पर्दावहै पर्दामहै। एवं प्रार्थना शक्यते वा? भवान् पर्दताम् अथवा आज्ञा। अतः सर्वत्र लकारेषु प्रयोगाः स्युः इति वक्तुं न शक्यते। अस्तु। लङि अपर्दत अपर्देताम् अपर्दन्त अपर्दथाः अपर्देथाम् अपर्दध्वम् अपर्दे अपर्दावहि अपर्दामहि। विधिलिङि पर्देत पर्देयातां पर्देरन् पर्देथाः पर्देयाथां पर्देध्वं पर्देया पर्देवहि पर्देमहि। आशीर्लिङि पश्यन्तु। आशीर्लिङ् आशीर्वादः कस्मैचित् शक्यो वा यद् भवान् पर्दमानः भवतु इति। पर्दमानः भूयाः इति। अतः सर्वस्मिन् लकारे सर्वेषामपि धातूनां रूपाणि प्रयुज्येरन् इति वक्तुं न शक्यते। अस्तु। तथापि रूपाणि वदामः। आम् तत्र कथम् आशीर्लिङ्गे पर्दिशीष्ट पर्दिशीयास्तां पर्दिशीरन् पर्दिशीष्ठाः पर्दिशीयास्तां पर्दिशीध्वं पर्दिशीय पर्दिशीवहि पर्दिशीमहि। लुङि अपर्दिष्ट अपर्दिशाताम् अपर्दिशत अपर्दिष्ठाः अपर्दिशाथाम् अपर्दिध्वम् अपर्दिध्वम् अपर्दिशि अपर्दिष्वहि अपर्दिष्महि। ततः लृङि अपर्दिश्यत अपर्दिश्येताम् अपर्दिश्यन्त अपर्दिश्यथाः अपर्दिश्येताम् अपर्दिश्यध्वम् अपर्दिश्ये अपर्दिश्यावहि अपर्दिश्यामहि। एवं रीत्या लृङि च रूपाणि अत्र ज्ञेयानि। सम्यक्। अग्रे कथयति यति इति मूले अस्ति खलु धातुः। कः? यति प्रयत्ने एवं खलु। अस्य धातोः रूपाणि अधुना वक्तव्यानि। व्याख्याता कथयति ईदित्वम् इण्निषेधार्थं नाम तदेव श्वीदितो निष्ठायाम् इति पूर्वमुक्तं खलु तदर्थम् इति भावः। अतः तत्र लटि कथं रूपाणि इति चेत् यतते यतेते यतन्ते यतसे यतेथे यतध्वे यते यतावहे यतामहे। सम्यक्।
अग्रे कथयति येत इति मूले उक्तं खलु येते इति एवं किल। तर्हि तत्र कथयति अद एकलमध्यनादेशादेर्लिटि इति एत्वाभ्यासलोपौ इति एवं किल। नाम तत्र यत यत् यत् ए यत् नाम तदेव अत एकलमध्यनादेशादेर्लिटि इत्यनेन अभ्यासलोपः एत्वञ्च येत येते इति। तर्हि कथं रूपाणि येते येताते येतिरे येतिषे येताथे येतिद्वे येते येतिवहे येतिमहे एवं किल। एवमेव किल रूपाणि। अग्रे कथयति अग्रे अस्माभिः रूपाणि वक्तव्यानि खलु अस्य अन्यानि अपि। लुटि कथं यतिता यतितारो यतितारः यतितासे यतितासाथे यतिताद्वे यतिताहे यतितास्वहे यतितास्महे। ततः यतिष्यते यतिष्येते यतिष्यन्ते यतिष्यसे यतिष्येथे यतिष्यद्वे यतिष्ये यतिष्यावहे यतिष्यामहे। सम्यक्। ततः लोट् यततां यततां यतेतां यतन्ताम् एवं किल। यतस्व यतेथां यतध्वं यते यतय्यतावहै यतामहै। लङ् अयतता अयते अयतेताम् अयतन्त अयतथाः अयतेथाम् अयतन् अयतध्वम् अयते अयतावहि अयतामहि। ततः तत्र लङः पश्चात् विधिनिङ् लकारः यतेत यतेयातां यतेरन् यतेथाः यतेयाथां यतेध्वं यते यतेय यतेवहि यतेमहि। आश्रीलिङ् लकारः यतिशिष्ट यतिशीयास्तां यतिशीरन् यतिशिष्ठाः यतिशीयास्तां यतिशीध्वं यतिशीय यतिशीवहि यतिशीमहि। सम्यक्। तदनन्तरं तत्र आशीलिङ्लकारे इदं चिन्तितं खलु। लुङ् लकारे अयतिष्ठ अयतिषाताम् अयतिषतः अयतिष्ठाः अयतिषाथाम् अयतिड्ढम् अयतिषि अयतिष्वहि अयतिष्महि। लृङ् लकारे अयतिष्यत अयतिष्येताम् अयतिष्यध्वम् अयतिष्ये नैव अयतिष्यथाः अयतिष्येथाम् अयतिष्यध्वम् अयतिष्ये अयतिष्यावहि अयतिष्यामहि इति लृङि च रूपाणि अत्र ज्ञेयानि। सम्यक्। ततः अग्रे कथयति यूतृ जूतृ इति एवं किल। मूले रूपद्वयं धातुद्वयम् उक्तं खलु यूतृ जूतृ भासने इति कथयति ऋदित्वं नाग्लोपिषः सुरिताम् इत्याद्यर्थं। नाम तत्र सन्नुल्लघुनिचङ्परेण ग्लोपे इत्यनेन प्राप्तस्य ह्रस्वस्य निषेधार्थं तत्र सूत्रमग्रे पठिष्यते नाग्लोपिषः सुरिताम् इति। अतः तत्र तस्य निषेधस्य प्रवृत्त्यर्थं तत्र नाम ऋदित्सु अपि सः निषेधः प्रवर्तेत। तदर्थं तत्र ऋदित्करणं धातुषु पठ्यते। तच्च अनुपदमेव अग्रे स्फुटीभविष्यति। सम्यक्। ततः अत्र आदौ युतृ इति धातोः रूपाणि व्याख्यात्रा अपि च मूले उच्यमानानि वर्तन्ते। कथयति व्याख्याता योतते इति मूले पश्यामः। योतते युयुते इति रूपद्वयं दत्तं वर्तते। कथयति शपि लघुवद्गुणः एवं खलु। तर्हि कथं रूपाणि योतते योतेते योतन्ते योतसे योतेथे योतद्वे योते योतावहे योतामहे। सम्यक्। अग्रे कथयति युयुत इति नाम लिटः अपि एकं रूपं तत्र मूले प्रदत्तं वर्तते। युयुते तत्र कथयति असंयोगात् लिट् कित्वान्न गुणः एवं किल। अन्यथा युयोते इति किमपि अनिष्टं रूपं भवति स्म। इदं च पूर्वं पठितमेव वर्तते। अस्तु। तर्हि कथं रूपाणि युयुते युयुताते युयुतिरे युयुत्से
तिषे युयुताथे युयुतिध्वे युयुते युयुतिवहे युयुतिमहे तत्र लुटि इति चेत् योतिता योतितारो योतितारः योतितासे योतितासाथे योतिताध्वे योतिताहे योतितास्वहे योतितास्महे सम्यक्। तदनन्तरं लुटः अनन्तरं लृट् योतिष्यते योतिष्येते योतिष्यन्ते योतिष्यसे योतिष्येथे योतिष्यध्वे योतिष्ये योतिष्यावहे योतिष्यामहे सम्यक्। ततः तत्र लङ् अयोतता अयोतेताम् अयोतन्त अयोतथाः अयोतेथाम् अयोतध्वम् अयोते अयोतावहि अयोतामहि विधिनिङ् योतेत योतेतां योतेरन् योतेथाः योतेयाथाम् योतेध्वम् योतेय योतेवहि योतेमहि आशीर्लिङ् योतिशिष्ट योतिषीयास्तां योतिषीरन् योतिशिष्ठाः योतिषीयास्तां योतिषीध्वम् योतिषीय योतिषीवहि योतिषीमहि लुङ् अयोतिष्ठ अयोतिषाताम् अयोतिषत अयोतिष्ठाः अयोतिषाथाम् अयोतिध्वम् अयोतिषि अयोतिष्वहि अयोतिष्महि लृङ् अयोतिष्यत अयोतिष्येताम् अयोतिष्यन्त अयोतिष्यथाः अयोतिष्येथाम् अयोतिष्यध्वम् अयोतिष्ये अयोतिष्यावहे अयोतिष्यामहे एवञ्च अस्य रूपाणि भवन्ति। अग्रे तत्र मूले अन्यस्य धातोः अपि रूपाणि प्रदत्तानि वर्तन्ते। कः सः? जुतृ इति। जुतृ अयमपि भासनार्थे एव वर्तते। भासनं नाम तद् दीप्तिविशेषः। ज्योतते इति एकं रूपं दत्तं लटः, जुजुते इति रूपं दत्तं लिटः। वयं तु सर्वाणि रूपाणि वदिष्यामः। लटि ज्योतते ज्योतेते ज्योतन्ते ज्योतसे ज्योतेथे ज्योतद्भे ज्योते ज्योतावहे ज्योतामहे। ततः लिटि लिटि तत्र जुजुते इति रूपं दत्तम् एवं खलु। तद् असंयोगात् लिट् इत्यन् इति कारणात् तत्रापि गुणः न भवति पुगन्तलघुपदस्य चैतन्येन एवं किल। अतः तदेव जुजुते जुजुताते जुजुतिरे जुजुतिषे जुजुताथे जुजुतिध्वे जुजुतिषे जुजुतिवहे जुजुतिमहे जुजुते जुजुतिवहे जुजुतिमहे एवं किल। तदनन्तरं लुट् ज्योतिता ज्योतितारो ज्योतितारः ज्योतितासे ज्योतितासाथे ज्योतिताध्वे ज्योतिताहे ज्योतितास्वहे ज्योतितास्महे ज्योतिष्यते ज्योतिष्येते ज्योतिष्यन्ते ज्योतिष्यसे ज्योतिष्येथे ज्योतिष्यध्वे ज्योतिष्ये ज्योतिष्यावहे ज्योतिष्यामहे एवं किल। तदनन्तरं तत्र आम् लोट् अजोतता अजोते नैव आमां लोट् ज्योततां ज्योतेतां ज्योतन्तां ज्योतस्व ज्योतेतां ज्योतध्वं ज्योतयि ज्योतावहै ज्योतामहै। तदनन्तरं लङ् अजोतत अजोतेताम् अजोतन्त अजोतथाः अजोतेथाम् अजोतध्वम् अजोते अजोतावहि अजोतामहि विधिलिङ् ज्योतेत ज्योतेयातां ज्योतेरन् ज्योतेथाः ज्योतेयाथां ज्योतेध्वं ज्योते ज्योतेय ज्योतेवहि ज्योतेमहि आशीर्लिङ् ज्योतिषिष्ठ ज्योतिषीयास्तां ज्योतिषीरन् ज्योतिषिष्ठाः ज्योतिषीयास्तां ज्योतिषीध्वं ज्योतिषीय ज्योतिषीवहि ज्योतिषीमहि एवं किल। तदनन्तरं तत्र आशीर्लिङ्गः पश्चात् कः लकारः? लुङ् लकारः अजोतिष्ठ अजोतिषाताम् अजोतिषत अजोतिष्ठाः अजोतिषाथाम् अजोतिध्वम् अजोतिषि अजोतिष्वहि अजोतिष्वहि अजोतिष्महि एवं रीत्या रूपाणि। सम्यक्। अग्रे व्याख्याता कथयति विथृवेथृ इति मूले पश्यन्तु। विथृवेथृ याचने एवं किल। कथयति द्वितीयान्ताविमौ इति तवर्गस्य द्वितीयशब्दः अन्ते अस्ति अत्र विथ् इति। अपि च वेथ् इति ऋ इति यः वर्तते तत्र पठितः सः तु अनुबन्धरूपः वर्तते, नाम इतसंज्ञकत्वेन पठितः वर्तते सूत्रकारेण इति भावः।
एवं किल। कथयति अग्रे व्याख्याता, ननु विद्धृ इत्येव अस्तु लघुपदगुणे सति वेथतः इत्यस्य अविशिष्टत्वात् इत्यत आह विविधे विवेथ इति। अस्तु, एतं विषयं पश्चात् पश्यामः। नाम आदौ लट्लकारस्य रूपाणि कथयामः। लट्लकारस्य रूपाणि अनयोः द्वयोः अपि नोक्तानि सन्ति। अतः वेथ इत्यस्य वेथते, वेथिते, वेथन्ते, वेथसे, वेथेथे, वेतद्वे, वेथद्वे, वेथे, वेथामहे, वेथामहे, एवं खलु। तत्र अग्रे रूपं तत्र मूले प्रदत्तं वर्तते। विविधे इत्येव साक्षात् रूपं प्रदत्तं वर्तते। विविधे विवेथे इति रूपद्वयं भवति, नाम भेदः रूपेषु अस्ति इति भावः। कथयति, ननु विद्धृ इत्येव अस्तु, एवं किल। लघुपदगुणे सति वेथते इत्यस्य अविशिष्टत्वात्, नाम लघुपदगुणं कुर्मः यदि, तर्हि वेथधातोः वेथते इति लभ्यते। विथधातोः, नाम विथधातोः लघुपदगुणं कुर्मः यदि, तर्हि वेथते इति रूपं लभ्यते, एवं किल। तर्हि वेथधातुः तु स्वाभाव्येन एव वकारात् परतः एकारः अस्ति खलु। अतः तत्र तु वेथते इति रूपं लभ्यते एव। अतः लिटः उभाभ्यामपि समानं रूपमेव दृश्यमानं वर्तते खलु, एवं खलु पुगन्तलघुपदगुणे सति। अतः तदेव, नाम इत्यतः आह, नाम अतः कथयति विविधे विवेथे इति, नाम वृथेर्धातोर्विषये इति रूपं, नाम वृथ इति नैव, वेथृधातोर्विषये इति रूपं, नाम तत्र लिटि अत्र विवेचनं क्रियमाणं वर्तते। धातुद्वये अपि व्यत्यासः उच्यमानः वर्तते। नाम विथधातोः पृथक्तया आवश्यकता वर्तते, वेथधातोः च पृथक्तया आवश्यकता वर्तते। धातुद्वयमपि स्यान्नाम तत्र ऋकारान्तं, तथापि उभयोः अपेक्षा वर्तते। यतोहि लिटि अत्र रूपभेदः दृश्यते। कथं, तदेव नाम विथ इति धातोः पक्षे तु तत्र विविधे इति विथधातोः दृश्यते, विवेथे इति वेथधातोः दृश्यते इति भावः। सम्यक्। तदेव कथयन्नस्ति, विथृधातोस्तु असंयोगालिट् इति गुणाभावे, नाम इति कित्वात् गुणाभावे विविध इति रूपम् इति भावः इति, एवं खलु। असंयोगालिट् इति कित्वं भवति, कित्वे सति गुणाभावः भवति, गुणाभावे सति विविधे इत्येव प्रयोगः भवति इति भावः। अतः विथधातोः लिटि कथं रूपाणि, नाम तस्य अस्माभिः तत्र लटिरूपाणि उक्तानि खलु। विथृधातोः कथं, तदेव वेथते, वेथेते, नाम लघुपदगुणः तत्र भवति। लिटिभेदः वर्तते। लिटि कथं रूपाणि, विविधे, विविधाते, विवत्थिरे, विविधासे, नैव लिटि खलु वयं वदन्तः स्मः। पुनः वदामि, विविधे, विविधाते, विवथिरे, विवथिद्वे, क्षन्तव्यं, विवथिषे, विवथिषे, विवतासाथे, क्षन्तव्यः, विवथिषे, अत्र कथं रूपं, विविधाते, एवं खलु। विविधाथे, यतोहि थकारः अत्र स्वाभावेन अस्ति खलु। बहुवचने विविथिद्वे, विविधे, विविधिवहे, विविधिमहे। पुनः एकवारं वदन्नस्मि, स्पष्टतया वक्तुं यत्नं करिष्यामि। तत्र विविधे, विविधाते, विविधिरे, विविधिषे, विविधाथे, विविधिद्वे, एवं खलु। तदनन्तरं विविधे, विविधिवहे, विविधिमहे इत्येवं रीत्या अत्र रूपाणि अस्माभिः बोध्यानि। सम्यक्। इतः अग्रे तत्र तदेव लुट् भवति। लुटः आरभ्य अन्यानि च यानि रूपाणि भवन्ति। विथधातोः तानि श्वः द्रक्ष्यामः। तदनन्तरं वेथधातोः अपि सर्वाणि रूपाणि अत्र
वयं द्रक्ष्यामः। तानि च तत्र अग्रिमे पाठे एव पठिष्यन्ते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे अयं 55 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।